अभिवादने अहमस्मि नीतीश भारद्वाजः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ प्रमुखाः वार्ताः। संसदः अर्थसंकल्पना सत्रमद्यारभते। वित्तमन्त्री पदासीना निर्मला सीतारमणः संसदि आर्थिक सर्वेक्षणमद्य प्रस्तुतं कुर्यात्। सत्रावधौ 6 विधेयकानि अपि प्रस्तोष्यते। सर्वोच्च न्यायालये कांवड़यात्रीणां मार्गेषु नामफलक प्रकरणे अद्य वादश्रवणं भवेत्। उत्तर प्रदेश प्रशासनस्य आदेशाय समाह्वानम्। सर्वोच्च न्यायालये नीट परीक्षा भ्रष्टाचार प्रकरणे 40 याचिकासु अद्य वादश्रवणम्। एनटीए इत्यनेन न्यायालयस्य आदेशानुसारं परीक्षा केन्द्रानुगुणं परिणामम् उद्घुष्टमासीत्। धार भोजशालायाः पुरातात्विक सर्वेक्षणस्य वृत्तमद्य मध्यप्रदेशस्य उच्चन्यायालये प्रस्तोष्यते। 98 दिवसात्मकम् उत्खननानन्तरं प्रस्तूयते वृत्तम्। महाराष्ट्रस्य नैकेषु भागेषु अतिवृष्टिकारणात् रक्तवर्णीया संचेतना। नागपुरे भण्डारा इत्यत्र च अद्य विद्यालयाः पिहिताः भविष्यन्ति। उत्तराखण्ड हिमाचल राज्ययोः अपि अतिवृष्टेः संचेतना। संयुक्त राज्य अमेरिका देशे राष्ट्रपति निर्वाचनात् जो बाइडेनः स्वकं पृथक् कृतवान्। बाइडेनः स्वस्य स्थाने कमला हैरिस इत्यस्याः नाम्नः प्रस्तावं कृतवान्। श्रावणमासस्य प्रथमे सोमवासरे देशस्य मन्दिरेषु भक्तानां सम्मर्दः। उज्जैने बाबा महाकालस्य अभवत् भस्मारार्तिक्यम्। श्रावणमासस्य कावड़यात्रापि अद्यारभते। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र विश्वरिक्थसमितेः 46तमस्य सत्रस्य उद्घाटनं कृतवान्। भारते प्रथमवारम् आयोजिते एतस्मिन् सत्रे 50-उत्तरैकशताधिक देशेभ्यः 2000 प्रतिनिधयः भागं गृह्णन्ति। एतस्मिन् आयोजने महत्त्वपूर्णविषयेषु विमर्शः क्रियते। स्वीय भाषणे प्रधानमन्त्री भारतस्य गौरवपूर्ण रिक्थस्य उल्लेखं कृतवान्। यहाँ मौजूद वर्ल्ड एक्सपर्ट्स को उत्तर प्रदेश के सिनौली में मिले सबूतों के बारे में जरूर जानना चाहिए। सिनौली की फाइंडिंग्स कॉपर एज की हैं, लेकिन ये इंडस वैली सिविलाइजेशन की जगह वैदिक सिविलाइजेशन से मेल खाती है। 2018 में वहां एक 4000 साल पुराना रथ मिला है। वो हॉर्स ड्रिवन था। ये शोध, इन नए तथ्य बताते हैं कि भारत को जानने के लिए अवधारणाओं से मुक्त नई सोच की जरूरत है। सत्रम् अद्य प्रभृति समारभते। जुलै मासस्य 22 दिनाङ्कतः आरभ्य एतत् सत्रम् अगस्त मासस्य 12 दिनाङ्कं यावत् भविष्यति। एतस्मिन् सत्रावधौ वित्तमन्त्री निर्मला सीतारमणवर्या श्वः अर्थसङ्कल्पपत्रं प्रस्तोष्यति। ततः पूर्वम् अद्य सदने आर्थिक सर्वेक्षणम् उपस्थापयिष्यते। प्राइवेट सत्रावधौ सदने आहत्य 6 नूतनानि विधेयकानि अपि चर्चिष्यन्ते। अथ च कतिपयानि विधेयकानि अभ्युपगमनाय अपि उपस्थापयिष्यन्ते इति। वित्तमन्त्री पदासीना निर्मला सीतारमणवर्या अद्य संसदि ऐषमः आर्थिक सर्वेक्षणं प्रस्तुतं कुर्यात्। मोदी प्रशासनस्य तृतीय कार्यकालस्य प्रथमम् अर्थसंकल्पनापत्रं श्वः सदने उपस्थापयिष्यते। अद्य संसदीय परम्परानुसारम् अर्थसंकल्पपत्रस्य उपस्थापनायाः एकदिनपूर्वम् आर्थिक सर्वेक्षणं प्रस्तुतं भवति। अवधातव्यं यत् आर्थिक सर्वेक्षणं वस्तुतः अङ्कपत्रमिव भवति, यस्मिन् विगत वित्तवर्षस्य लेखादिविवरणं भवति। अनेन आर्थिक सर्वेक्षणेन सामान्यजनता द्वारा कृतस्य निवेशस्य अर्थारक्षणस्य
महार्गतायाः अन्येषां च प्रमुखविषयाणां वर्तमानस्थितिः अभिज्ञायते। संसदः अर्थसङ्कल्पसत्रस्य अद्य प्रभृति आरम्भः सङ्कल्पितः अस्ति। इतः पूर्वं गतदिवसे प्रशासनपक्षतया सर्वदलीयम् उपवेशनं समाकारितमासीत्। एतस्मिन् उपवेशने 44 दलानां 55 नेतारः सहभागं कृतवन्तः। उपवेशने संसदः सत्रं सुचारुरूपेण प्रवर्तनाय चर्चा अभवत्। विपक्षीदलैः एतस्मिन् उपवेशने अनेके परामर्शाः उपस्थापिताः। तत्रैव राष्ट्रियजनतान्त्रिकसंयुत्या सम्बद्धैः दलैः अपि स्वराज्यैः सम्बद्धाः विषयाः संसदि उपस्थापनाय संसूचिताः। उत्तरप्रदेशे कावड़ इति पवित्र जलानयनयात्रायाः अवधौ खाद्यसामग्रीविक्रेतॄणाम् आपणेषु स्वामिनां नाम्नां लेखनविषयः अधुना सर्वत्र श्रूयमाणः अस्ति। विषयेऽस्मिन् देशे बहुविधप्रकारिका चर्चा प्रवर्तमाना अस्ति। अद्य च श्रावणमासः आरभते। प्रथमः च सोमवासरः अस्ति। अथ अद्य प्रभृति कावड़यात्रिणां सम्मर्दः अपि अभिवृद्धः भवेत्। एतन्मध्ये एव एतस्मिन् विवादिते प्रकरणे शीर्षन्यायालये अद्य वादश्रवणं भवेत्। एसोसिएशन फॉर प्रोटेक्शन ऑफ सिविल राइट्स इति नामधेयेन स्वयं सेवी समूहेन शीर्षन्यायालये याचिकाम् उपस्थाप्य उत्तरप्रदेश प्रशासनस्य आदेशं निरस्तीकर्तुं पृष्टमासीत्। न्यायमूर्तिनोः ऋषिकेश रॉय अथ जस्टिस SVN भट्टी इत्यनयोः पीठे एतत् वादश्रवणं भवेत्। भाजपादलस्य महाराष्ट्राधिवेशने भाजपादलस्य वरिष्ठनेता केन्द्रीयगृहमन्त्री सहकारितामन्त्री च अमित शाहः महाराष्ट्रं गतवान्। अधिवेशने स्वीयं सम्बोधने अमित शाहः शरद पवार उद्धव ठाकरे इत्येतौ कट्वालोचितवान्। अमित शाहः उक्तवान् यत् शरद पवारः भ्रष्टाचारस्य संस्थाः निर्मितवान्, एतत् सर्वं न चलिष्यति इति। रक्षा राज्यमन्त्री संजय सेठः कारगिल विजय दिवसस्य रजतजयन्त्यवसरे पटनानगरे आयोजिते वीरनारी सम्मान समारोहे भागं गृहीतवान्। कार्यक्रमं सम्बोधयन् सः सैनिकानां, पूर्वसैनिकानां, तेषां परिवाराणां च कल्याणाय प्रशासनस्य प्रतिबद्धता विषये उक्तवान्। सः कारगिलयुद्धे देशाय स्वप्राणान् त्यक्तवन्तेभ्यः वीरसैनिकेभ्यः श्रद्धाञ्जलिमपि अर्पितवान्। जम्मूकश्मीरस्य रियासी जनपदे भीषणा एका मार्गदुर्घटना जाता। एतस्यां मार्गदुर्घटनायां 3 जनानां मृत्युः अभवत्। तत्र बिड्डा इति क्षेत्रे एकं पिकअप ट्रक इति भारवाहियानम् अनियन्त्रितं भूत्वा प्रायः 300 फीट् गह्वरी खात्याम् अपतत्। एतस्मिन् वाहने 4 जनाः आरूढाः आसन्, येषु 3 तु तत्स्थले एव मृत्युः अभवत्। तत्रैव 4 गभीररूपेण व्रणितः अस्ति। स च 4 जनः रियासी जनपदस्य जनपदचिकित्सालये प्रवेशितः आसीत्। नेपालदेशस्य नवनियुक्तः प्रधानमन्त्री KP शर्मा ओली इत्येषः रविवासरे संसदि सहजतया विश्वासमतम् अवाप्तवान्। प्रायः एकसप्ताहात् पूर्वमेव सः देशे संयुतिप्रशासनस्य नेतृत्वार्थं शपथं स्वीकृतवान् आसीत्। प्रशासनं स्रष्टुं नेपालदेशस्य 75,200 सदस्यीयां प्रतिनिधिसभायां न्यूनातिन्यूनं 38,100 सदस्यानां समर्थनम् आवश्यकं भवति। ओली इत्यसौ तु 88,100 मतानि प्राप्तवान्। अद्य श्रावणमासः आरभते। प्रथमः च सोमवासरः अद्य अस्ति। अद्य प्रभृति कावड़यात्रिणां सम्मर्दः अपि अभिवृद्धः भवेत्। श्रावणमासस्य प्रथमे सोमवासरे देशस्य मन्दिरेषु भक्तानां सम्मर्दः दृश्यमानः अस्ति। उज्जैनं समेत्य देशस्य सर्वेषु मन्दिरेषु पूजार्चनं, रुद्राभिषेकादिपूजनं च क्रियमाणानि सन्ति।
तत्रैव महाराष्ट्रस्य नैकेषु भागेषु अतिवृष्टिकारणात् रक्तवर्णीया सञ्चेतना प्रकाशिता अस्ति। नागपुरे, भण्डारा इत्यत्र च अद्य विद्यालयाः पिहिताः भविष्यन्ति। उत्तराखण्ड, हिमाचलराज्ययोः अपि तत्र अतिवृष्टेः सञ्चेतना ख्यापिता अस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।